So, welcome everyone. Today we are going to host this exclusive Sanskrit podcast because nowadays the Sanskrit podcast is getting famous day by day. Srinivas Varkhedi महोदयः अद्य अस्माभिः सह सम्मिलितः अस्ति. महोदयः केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः अस्ति तथा संस्कृतभारत्याः अखिल भारत उपाध्यक्षः इति दायित्वं वहन् कार्यरतः अस्ति. स्वागतं महोदय. नमस्ते महोदय. नमस्ते. सर्वेभ्यः पेस् तमिळ पेस् इति दूरदर्शन प्रेक्षकाणां सर्वेषामपि मदीय वन्दनानि. महान् सन्तोषः भवान् अत्र आगतवान् इति. किम् इत्युक्ते इदानीं तु संस्कृतस्य अमृतकालः इति वयं वदन्तः स्मः. अधिकाः संस्कृतं पठितुम् आरब्धवन्तः, संस्कृतं पठितुम् आदरं प्रकटयन्ति. भवतः बाल्यकालः कथम् आसीत्? तदा संस्कृते आसक्तिः जनानां कथम् आसीत्, इदानीं कथम् अस्ति? कम्पारिसन् वयं कर्तुं शक्नुमः वा? एवम् अवश्यम्. अहमेव तद्भेदं पश्यामि. वस्तुतस्तु इदानीं भारतस्य अमृतकालः, भारतविद्यायाः अमृतकालः, भारतीयभाषाणाम् अमृतकालः, भारत्यास्तु अमृतकालः एव. भारती इति किमर्थं मया उक्तं? संस्कृतस्य अत्यन्तं प्राचीनं नाम भारती. संस्कृतमिति व्यवहारः संस्कृते नासीत्. संस्कृतस्य भारती इति व्यवहारः आसीत्. यथा कन्नडदेशीयानां कन्नडभाषा, गुजरात्देशीयानां गुजरातीभाषा, तमिळदेशीयानां तमिळभाषा, मलयाळदेशीयानां मलयाळभाषा, हिन्दीदेशीयानां हिन्दीभाषा, भारतीयानां भारती. भारतीयानां भाषा भारती. अर्थात् भारतस्य अभिज्ञानम् एकभाषारूपेण अखण्डभाषारूपेण भारती इति संस्कृतस्य नाम. किमर्थं मया इदमुक्तं? मम बाल्यकाले एषा संस्कृतिः नासीत्. तदानीं शास्त्रज्ञानार्थम् अथवा वैदिकज्ञानार्थं संस्कृतमिति भावः आसीत्. इदानीं भारतस्य नूतनजागरणकाले यथायथं प्रधानमन्त्री नरेन्द्रमोदी महोदयस्य एका उद्घोषणा आसीत्. भारतस्य शतवर्ष स्वातन्त्र्योत्सवकाले विकसितभारतस्य निर्माणं करणीयं. तदर्थं कानि साधनानि इति योजनकाले तेन शिक्षा एकं साधनम् इति राष्ट्रीयशिक्षानीतिः आनीता. तदनन्तरं तत्र भारतीयभाषाणां माध्यमेन शिक्षा इति भारतीयभाषाः साधनत्वेन योजिताः. भारतीयविद्याः अर्थात् भारतमूलाः याः विद्याः सन्ति तासां विद्यानामपि महत्त्वम् इत्यपि, भारतीयकलानां, भारतीयशिल्पानाम् अर्थात् स्किल्स्, भारतीयक्रीडानाम् इति अखण्डभारतस्य यत् सर्वमस्ति तत्सर्वम् अद्य महत्त्वं प्राप्नोति. तत्र संस्कृतमपि तादृशेषु अखण्डतायाः भारतस्य अखण्डतायाः सूत्रं, भारतीयभाषाणां मूलं, भारतीयविद्यानां मूलं संस्कृतमिति हेतोः संस्कृतस्यापि अयम् अमृतकालः. भारतस्य उत्थाने संस्कृतम् अवश्यम् अपेक्षितमिति अयं कालः. एतेन कारणेन मम बाल्यकाले संस्कृताध्ययनं केवलं वैदिकानां, केवलं केषाञ्चिदेव छात्राणां ये वैदिकज्ञानमिच्छन्ति तेषामेव इत्यासीत्. अधुना ये केपि भारतस्य विषये ज्ञातुमिच्छन्ति, भारतीयविद्यानां विषये ज्ञातुमिच्छन्ति, सर्वेषामपि संस्कृतम् अपेक्षितमिति एका नूतना जागृतिः आगता. तेन कारणेन संस्कृतं सर्वेषाम् इत्यपि जागृतिः आगता. पूर्वं सर्वेषां केषाञ्चित्, इदानीं संस्कृतं सर्वेषाम्. अयं भेदः, तेन कारणेन संस्कृतविषये जनानाम् आसक्तिः अधिका जाता अस्ति. भवान् इदानीं तु केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिः अस्ति. भवान् यदि छात्राणां मनसि किम् अस्ति इति वक्तुं शक्नोति चेत् सम्यक्. किमित्युक्ते छात्राः किं चिन्तयित्वा संस्कृतं स्वीकुर्वन्ति इति अस्ति किल, तेषाम् अपेक्षा का अस्ति? यद्यपि कश्चन कालः आसीत् छात्राः किमपि अज्ञात्वा संस्कृतलोकं प्रविशन्ति स्म. संस्कृतं किमर्थमित्यपि न जानन्ति, संस्कृतं पठित्वा किं करणीयमित्यपि ते न जानन्ति स्म. केवलं परम्परातः संस्कृतम् अध्येतुं जनाः पितरः प्रेषयन्ति स्म, अतः संस्कृतं पठन्ति स्म. इदानीं कालः भिन्नः जातः. छात्राः संस्कृताध्ययनाय प्रवृत्ताः. ते एनं प्रश्नं मनसि कृत्वा एव आयान्ति. संस्कृतं पठित्वा मया किं करणीयम् इति ज्ञात्वा एव आयान्ति. परन्तु एतन्नास्ति संस्कृतं पठित्वा उत्तमवृत्तिं प्राप्नोमि, जाब् एतदर्थं संस्कृते आगच्छामि इति नास्ति. इदानीं 50% जनाः छात्राः मया परीक्षिताः, पृष्टाश्च किमर्थं संस्कृतम् अध्येति इति मया पृष्टाः.
ये छात्राः मया लक्षिताः, अर्थात् एकः मित्रं मम गृहम् आगतः, सः मां पृष्टवान्, सः इंजिनियरिङ्ग् कालेज् मध्ये आचार्यः प्रोफेसर् अस्ति, तस्य पुत्रीं सः संस्कृतं पाठयितुम् इच्छति स्म। एवं दशाधिक उदाहरणानि मया दृष्टानि। पितरौ अत्यन्तं समृद्धौ, तेषां पुत्रं यत्किमपि पाठयितुं तौ समर्थौ, परन्तु संस्कृते सः प्रवेष्टुम् इच्छति, संस्कृताध्ययनं कर्तुम् इच्छति, अतः संस्कृताध्ययनाय ते प्रेषयन्ति। परन्तु किमर्थमिति यदा पृष्टं तदानीं सा उक्तवती, अहं संस्कृतं पठित्वा मम पैशन् अस्ति, अहं संस्कृतं पठित्वा किमपि नूतनं शोधयितुम् इच्छामि इति। अर्थात् रिसर्च् इति यदा अपेक्षा जाता जनानां, नूतनं किमपि अन्वेष्टव्यं, शोधनं करणीयमिति, तत् संस्कृतम् आश्रित्य कर्तुं शक्यते इति नूतनभावः छात्राणां मनसि उदितः अस्ति। अतः संस्कृताध्ययने, शास्त्राध्ययने प्रवृत्ताः सन्ति, न तु केवलं संस्कृतं पठित्वा वृत्तिं प्राप्नुयाम इति दृष्ट्या छात्राः 50% छात्राः नायान्ति। इतोपि नूतन ऐडियास् भवान् कल्पयन् अस्ति, संस्कृतम् इतोपि कथं जनानां समीपे नयामः इति। इतोपि कोर्सस् इव वयं स्वीकुर्मश्चेत् सम्यक् वा, नो चेत् अन्यत् किमपि अन्य उपायं कुर्मः चेत् सम्यक् वा? वस्तुतः संस्कृतं केवलं कक्षायाः विषयः न स्यात्, संस्कृतं जीवनस्य विषयः स्यात्। संस्कृतेन जीवनम्, अर्थात् संस्कृतेन जीवनं, भारतीयजीवनं जीवनीयमिति दृष्ट्या संस्कृतस्य अध्ययनं स्यात्। तद्दृष्ट्या समाजे संस्कृतं भवेत्, तदर्थं संस्कृतभारतीसदृशाः संस्थाः अपि कार्यं कुर्वन्ति, सामाजिकसंस्थान्यपि कार्यं कुर्वन्ति, अन्यविधशैक्षिकसंस्थाः अपि कार्यं कुर्वन्ति, मठाः, देवालयाः, योगसंस्थाः, एवं सर्वासां संस्थानां दायित्वमस्ति संस्कृतं जीवनस्य अङ्गं भवेदिति। तद् अपेक्षया तद् एकः पक्षः। संस्कृतविश्वविद्यालयाः अथवा अन्यविश्वविद्यालयाः ये संस्कृतविभागद्वारा संस्कृताध्ययने प्रवर्तन्ते, तेषापि दायित्वमस्ति यत् संस्कृतं कथम् इतोपि रुचिकरं स्यात्, आकर्षकं स्यात्। संस्कृतम् आकर्षकं भवति चेदेव खलु संस्कृते प्रवृत्ताः भवन्ति सामाजिकाः जनाः। इदानीं समाजे संस्कृतम् आकर्षकं जातमस्ति, परन्तु कक्षायां संस्कृतम् इतोपि आकर्षकं भवेत्। तदर्थं तदर्थं किं कर्तुं शक्नुमः? एकं तावत् संस्कृतस्य पाठनविधिः परिवर्तनीया। पाठनविधिः परिवर्तनीयः, तत्तु निश्चितम्। इदानीं बहुत्र विश्वविद्यालय धनानुदान आयोगे वा विश्वविद्यालयेषु वा नूतनविधयः स्वीकृताः, येन कारणेन संस्कृतम् आकर्षकं जातं। संस्कृतं केवलं भाषा न, अपि तु भाषा अपि। अर्थात् संस्कृतमाध्यमेन संस्कृतमिति एकः पक्षः, सरलसंस्कृतेन अन्येषां विषयाणां बोधनमित्यपरः पक्षः। संस्कृते यः विवेकः अस्ति, उदाहरणतया संस्कृतसूक्तयः जीवनस्य सर्वेषु क्षेत्रेषु उपयोगिन्यः भवन्ति। तद् जनाः न जानन्ति। अतः एव महाभारतं, रामायणं वा अथवा अस्माकं सुभाषितानि वा यावन्ति आकर्षकाणि सन्ति, तावत् आकर्षणं कस्मिन्नपि विषये नास्ति। अतः कोर्ट् मध्ये अर्थात् न्यायालयेषु वा वैद्यालयेषु वा आपणेषु वा संस्कृतस्य सुभाषितानि अत्यन्तम् आकर्षकाणि भवन्ति। अतः विवेकशीलानां संस्कृत आभाणकानि, संस्कृतसुभाषितानि अत्यन्तम् आकर्षकाणि भवन्ति इत्यतः तद्वारा आकर्षणं वर्धनीयम् अस्माभिः। कथाद्वारा संस्कृतस्य आकर्षणं वर्धनीयं, क्रीडाद्वारा संस्कृतस्य आकर्षणं वर्धनीयं। विषयमुखेन नानाविषयाणां विषये संस्कृते वयं यदि निरूपणं कुर्मः तर्हि छात्राणाम् आकर्षणं भवति। विधिविषये, आधुनिककाले वैद्यकविषये, स्वास्थ्यविषये, मनोरञ्जनविषये किं संस्कृतं न कुर्यात्। अतः संस्कृतं स्वीकृत्य अस्माभिः सर्वेषु क्षेत्रेषु प्रवेष्टव्यमिति, तद्वारा आकर्षणं करणीयम्। सरलसंस्कृतम् इति भवान् उक्तवान्। इदानीं संस्कृतं कथं भवेत् इति एकः प्रश्नः अस्ति। तथापि वयम् इदानीं सरलमानकसंस्कृतम् इति वयं वदन्तः स्मः। संस्कृतभारती इदानीं तु सरलमानकसंस्कृतमाध्यमेन संस्कृतस्य पाठनं कुर्वती अस्ति। तथापि केचन जनाः किं वदन्ति इत्युक्ते, सरलमानकसंस्कृतम् इति उक्त्वा संस्कृतभारती संस्कृतस्य नाशनं कुर्वती अस्ति। सरलसंस्कृतं मास्तु, संस्कृतं तु कठिनमेव भवेत् इति केचन वदन्ति किल। भवतः अभिप्रायः कः अत्र? व्याकरणमहाभाष्यं यदि पठति पतञ्जलेः, कोऽपि न वदति संस्कृतं कठिनं भवति इति। यदि भवान् अस्माकम् उपनिषदः पठति,
तर्हि कोऽपि न वदति संस्कृतं कठिनमिति। पञ्चतन्त्रादिकथाः यदि भवान् पठति, रामायणं पठति, रामायणम् आदिकाव्यं संस्कृतस्य, कोऽपि न वदति संस्कृतं कठिनमिति। संस्कृतं कदापि कठिनं नासीदेव, संस्कृतं कठिनं कृतम्। अर्थात् संस्कृतं सामान्यजनानां शास्त्रीयं संस्कृतं संस्कृतभाषायाः काठिनत्वात् कठिनं न, विषयाणां कठिनत्वात्। अर्थात् शास्त्रविषयाः अत्यन्तं गम्भीराः। अन्यभाषास्वपि आङ्ग्लभाषायामपि यदि गभीरं शास्त्रं यदि वर्ण्यते तर्हि सा आङ्ग्लभाषा सुलभा कस्यापि न भवति। न भाषाकारणतः अपितु तद्भाषायां निरूपितस्य विषयस्य कारणतः। अर्थात् शास्त्रकाले, शास्त्ररचनाकाले शास्त्रीयं संस्कृतं किञ्चित् कठिनमिव आसीत्, इव आसीत्। परन्तु इदानीं तत् ट्रान्सेण्डेशन् इति उच्यते। संस्कृतस्य नूतनविकासकाले पुनरेकवारं संस्कृतस्य ग्रहणकाले संस्कृतस्य नूतनं रूपम् आगतं। तद्रूपं प्राचीनरूपमिव। पूर्वतनं यत् संस्कृतस्य सरलं रूपम् आसीत् तत् पुनः अर्थात् संस्कृतस्य प्रकृतिः इदानीम् आगता, मध्ये किञ्चिदिव कठिनविकृतिः दृष्टा। अतः अधुना अहं कथयामि, संस्कृतं सरलप्रयोगेण संस्कृतस्य विकासः एव जायते। जनाः अधिकसङ्ख्यया यां भाषां स्वीकुर्वन्ति सा भाषा संस्कृतं भवेत्। संस्कृतस्य प्रकृतिः न त्यक्तव्या, परन्तु पाणिनिपरिधौ एवमेव, अत एव मानकमिति योजितमस्ति। संस्कृतं सरलं भवति इत्यतः संस्कृतम् अशिष्टं भवति इति नार्थः। शिष्टप्रयोगः यथा भवति तथा मानकसंस्कृतं प्रयोक्तव्यमित्येव अस्माकम् अभिप्रायः। मानकं नाम प्रमाणीकृतं, प्रमाणाश्रितं, पाणिनीयप्रयोगसिद्धं, पाणिनीयव्याकरणसिद्धम् एव संस्कृतं भवेत्। तस्य अर्थः एवं नास्ति यत् संस्कृतं कठिनं भवेत्। सरलं संस्कृतं पाणिनिसिद्धं भवेत्। तेन संस्कृतस्य रक्षा अपि भवति, विस्तारः अपि भवति। संस्कृतस्य विस्तारः जनानां स्वीकृतिरपि भवति। अहं श्रुतवान् यत् संस्कृतभारत्याः आरम्भकाले केचन शास्त्रज्ञाः संस्कृतभारत्याः विरोधं कृतवन्तः इत्यादिकम् अहं श्रुतवान्। इदानीं तु यत्र कुत्रापि वयं गच्छामः संस्कृतं पठनीयं चेत् संस्कृतभारती एव इति आगतं किल। एतत् ट्रान्सिशन् फेस् कथं पश्यति भवान्? अहं बाल्यकाले संस्कृतभारत्याम् अहमपि स्वयंसेवकरूपेण सर्वदापि आसम्। तदानीमपि पण्डिताः एवं कथयन्ति स्म, परन्तु तेषां काचित् दृष्टिरासीत्। अर्थात् भिन्नदृष्टिः आसीत्। का दृष्टिः? संस्कृतं सम्भाषणार्थं न इति दृष्टिः आसीत्। संस्कृतं केवलम् अध्ययनार्थम् इति दृष्टिः आसीत्। परन्तु यदा संस्कृतसम्भाषणं लोके आरब्धं तदा संस्कृतस्य स्वीकारः अधिकः जातः। तेन कारणेन महाविद्यालयेषु अपि छात्रसङ्ख्या वर्धिता। गृहं गृहं संस्कृतं गतं। तेन कारणेन संस्कृतमहाविद्यालयेषु अपि जनप्रवाहः आगतः, छात्राणां संख्या वर्धिता। तेन पण्डितपरम्परायामपि पण्डितमण्डलेपि कश्चन भावः आगतः, अस्तु गृहं गृहं प्रति संस्कृतं गच्छेत्, तेन अस्माकं लाभः अस्ति इति तेषां ज्ञानम् अभवत्। इदानीं तथा विरोधः नास्ति। इदानीं ते अवगतवन्तः। कथम् अवगमयितवन्तः? किमपि नास्ति। गृहं गृहं संस्कृतं गतं, ततः छात्राः विद्यालयं प्रविष्टाः। तदानीं तेषाम् एवं ज्ञानं जातं, मम कक्षा इदानीं सरला जाता। किमर्थं? गृहतः एव संस्कृतं पठित्वा छात्रः कक्षाम् आगच्छति। इदानीं शास्त्राध्ययनं सुलभं जातं। तेन कारणेन संस्कृतपण्डितानामपि मनसि परिवर्तनम् आगतं, यतः मम श्रमः दूरे गतः। इदानीम् अन्यथा प्रथमं यदा कक्षायां छात्रः प्रविशति स्म तस्य संस्कृतज्ञानस्य अभावात् किमपि न जानाति स्म। प्रथमं संस्कृतं कथं वक्तव्यं, कथं लेखनीयमिति पाठनीयम् आसीत्। इदानीं तत्सर्वं कृत्वा एव छात्रः आगच्छति। तेन कारणेन संस्कृतभारत्याः अनेन परिश्रमेण अध्यापकानां परिश्रमः न्यूनः जातः। तेन कारणेन ते सन्तुष्टाः। संस्कृतं सम्भाषणभाषा न इति वदन्तः आसन्। संस्कृतं यदा सम्भाषणपथतः च्युतः अभवत् तदा एव संस्कृतस्य अधोगतिः जाता इति वयम् अवगन्तुं शक्नुमः वा? अवश्यमेव। यतः पश्यतु, समाजे यस्य विषये धारणा एव नास्ति, विश्वासः नास्ति, इदानीं भवान् समाजे यादृशधारणा भवति तादृशधारणा सर्वत्र भवति, कक्षायामपि भवति।
सामान्यजनानां गृहेषु संस्कृतम् इदानीं प्रविशति चेत् तेषां संस्कृतविषये धारणा भिन्ना भवति। सम्भाषणद्वारा एव एतत् सम्भवति। भाषा इति भाषते इति भाषा इति वयं वदामः। एवं भाषणं अन्यथा भाषणद्वारा नास्ति न भवति। यथा मधुनः स्वादः कथमस्ति अथवा रुचिः कथमस्ति इति कोऽपि पृच्छति चेत् यः मधु नास्वादितवान् सः वक्तुं न शक्नोति। सम्भाषणद्वारा भाषायाः परिचयः जायते। श्रवणं कथनम् इत्यनेन भाषायाः आस्वादनं जायते। ततः पश्चात् अन्येन वक्तव्यं नास्ति संस्कृतम् एवमिति। इदानीं वयं पश्यामः संस्कृतक्षेत्रे वैविध्यम् आगतमस्ति, आगम्यमानमस्ति। उदाहरणार्थम् एक संस्कृतलघुचलच्चित्रोत्सवः अस्ति, पुनः अत्र रील्स् निर्माणम् इति अस्मिन् वर्षे शार्ट् फिल्म् फेस्टिवल् इत्युक्ते रील् फेस्टिवल् वयं कुर्मः। तथा एतत् ट्रान्सिशन् अस्ति किल, एतत्तु संस्कृताय आरोग्यदायकं वा न वा? पश्यतु, संस्कृतं संस्कृतं भवता अयं प्रश्नः कृतः। नूतनतन्त्रज्ञानस्य विनियोगः अथवा नूतनयुगे यानि क्षेत्राणि सन्ति तत्र संस्कृतस्य प्रयोगः करणीयो वा न वा, यदि क्रियते चेत् संस्कृतस्य विकासो वा हानिर्वा इति भवतः प्रश्नः। किमर्थं संस्कृतं देवालयस्य भाषा भवेत्? किमर्थं केवलं देवालयस्य भाषा इति का परिकल्पना एषा? संस्कृतं यथा देवालयस्य भाषा तथा मनोरञ्जनशालायाः अपि भाषा वर्तते। अतः संस्कृतेन भक्तिः यथा वर्धते तथा संस्कृतेन प्रीतिरपि वर्धते। संस्कृतेन मनोरञ्जनमपि भवति, देवरञ्जनमपि भवति। संस्कृतेन भुक्तिरपि लभ्यते, संस्कृतेन मुक्तिरपि लभ्यते। अतः भुक्तिमुक्तिप्रदायिनी एषा। यथा गङ्गा प्रवहति, गङ्गायाः प्रयोजनं केवलं मुक्तिः इति नास्ति, गङ्गायाः प्रयोजनं भुक्तिरपि भोजनमपि। यतः तत्र बहूनां वृत्तिः लभ्यते, भुक्तिरपि लभ्यते। अतः एषा परिकल्पना अस्माकमेव दोषः। अत्र इदानीम् एतादृशप्रयोगैः नवाचारैः, संस्कृते नवाचारैः जनाः अपि अत्र आकृष्टाः जाताः। तरुणानाम् आकर्षणाय एतेषां विनियोगः सर्वथा उपकारकः, अवश्यं करणीयः। अन्यथा नवाचारः यत्र नास्ति तत्र नवानाम् अभिरुचिरपि न भवति, तरुणानाम् अभिरुचिरपि न भवति। स्कोप् अस्ति, इतोपि करणीयम् इति भवान् चिन्तयति वा? एतद् आधुनिक अधिकं करणीयं। कीदृशम्? उदाहरणार्थं वयं यद् न कृतवन्तः एतत् कुर्मः चेत् सम्यक् इति भवतः मनसि किमपि अस्ति चेत् वक्तुं शक्नोति। अद्य एषु दिनेषु अहं नूतनदम्पती पश्यामि, पुत्रेण वा पुत्र्या सह इतस्ततः सञ्चरन्ति। तदा मया दृष्टं यथा गृहे इदानीं वृद्धाः न सन्ति बहुत्र, दम्पती द्वौ अपि कार्यं कुरुतः। अतः बालं वा बालिकां वा तूष्णीं स्थापयितुं तस्य हस्ते मोबैल् यन्त्रं यच्छन्ति। एकवर्षीयः बालः मोबैल् पश्यन् भवति। किं पश्यति इति मया दृष्टं। 90% बालाः कार्टून् पश्यन्ति। किं करणीयम् अस्माभिः इत्युक्ते तत् हिन्दीभाषया वा आङ्ग्लभाषया वा उपलभ्यते। तत् संस्कृतेन अपि वाग्योजनं कृत्वा वयं यदि चलच्चित्रम् अर्थात् कार्टून् प्रसारयामः तर्हि बालाः पितरोः अपेक्षया, पितरौ संस्कृतं न जानीतः परन्तु बालः संस्कृतेन वक्तुम् आरभते। अतः इतः परं किं करणीयम् इत्युक्ते संस्कृतप्रसाराय कार्टून् चित्राणि यानि भवन्ति तत्र संस्कृत डब्बिङ्ग्, संस्कृतस्य योजनं करणीयम्। अहं दृष्टवान् संस्कृतभारती यूट्यूब् चानल् मध्ये छोटा भीम् इति कार्टून् अस्ति, तत्र संस्कृत डब्बिङ्ग् कृत्वा ते अप्लोड् कृतवन्तः आसन्। बहु सम्यक् अपि आसीत्। बहु सम्यक्। तेन कारणेन पश्यतु, इदानीं वयं संस्कारं दातुम् इच्छामः बालानां कृते। पूर्वस्मिन् काले कः उपायः आसीत्? गृहे वृद्धाः ये आसन्, नाना नानी इत्युच्यते, तातपादाः ज्येष्ठाः गृहे ते आसन्, तद्वारा बालानां कृते संस्कारः संस्कृतिः प्राप्यते स्म। इदानीं सः उपायः नास्ति। मोबैल् द्वारा ते संस्कारं प्राप्नुवन्ति। यदि मोबैल् द्वारा संस्कृतं प्रवेशयामः तर्हि तद्वारा संस्कारं प्राप्नुवन्ति, किमर्थं न स्यात्? तथापि वयं लघुवयसि एव तान् ग्रहीतुमपि शक्नुमः। दुष्पथे सः एवं प्रेरितः न भवेत्। अतः यत्र इदानीं मोबैल् द्वारा यदि दुस्संस्कृतेः प्रचारः भवति तर्हि मोबैल् द्वारा संस्कृतेरपि प्रचारं वयं कर्तुं शक्नुमः। संस्कृतं तत्र उपायः भवितुम् अर्हति। पूर्वं तु संस्कृतभारत्याः आरम्भकाले
जनाः उच्चैः उक्त्वा प्रत्येकं गृहं गत्वा आगच्छन्तु संस्कृतं पठन्तु इति आमन्त्रणं कृतवन्तः। शिक्षकाः अधिकाः आसन्, स्वीकर्तारः केचन एव आसन्। इदानीं तु स्वीकर्तारः अधिकाः अभवन्, किन्तु तथापि इदानीं शिक्षकाणाम् अभावः, न्यूनाः एव सन्ति इति एका समस्या अस्ति। एतस्याः समस्यायाः एवम् अहम् अङ्गीकरोमि, एनां समस्यां स्वीकरोमि। अद्य उत्तमाः शिक्षकाः अल्पसङ्ख्याकाः जाताः सन्ति। कारणं किमस्ति इत्युक्ते अस्माकं शिक्षकप्रशिक्षणं न्यूनं जातमस्ति। सर्वकारीयव्यवस्थायां शिक्षणप्रशिक्षणं नास्ति, अन्यव्यवस्थायां शिक्षकप्रशिक्षणस्य महत्त्वं नास्ति। तेन कारणेन समाजे इदानीं शालासु, सामान्यशालासु ते यदा अहं गच्छामि कुलपतिरूपेण वा, प्राध्यापकरूपेण वा, संस्कृतविशेषज्ञरूपेण वा, अथवा संस्कृतभारत्याः प्रतिनिधिरूपेण वा यत्र कुत्रापि गच्छामि, जनाः मां पृच्छन्ति, सर वी आर रेडी टू ऑफर संस्कृत इन अवर स्कूल एंड कॉलेज, प्लीज गिव मी ए गुड टीचर। उत्तम शिक्षकः कुत्र गच्छामि, उत्तम शिक्षकः इत्यस्य अभिप्रायः कः इत्युक्ते यः बालान् पाठयितुं समर्थः स्यात्, अर्थात् मॉन्टेसरी ट्रेनिंग स्यात्, भाषा कथं पाठनीया इति सः अभिज्ञः स्यात्। यथा आङ्ग्लभाषा शिक्षिका वा गणितशिक्षिका वा भवति, शिक्षको वा भवति, तथा परिणतः स्यात्। भाषायामपि तस्य गतिः स्यात्, सङ्गीतं जानीयात्, नाटकम् अभिनेतुं जानीयात्, संस्कृतं भाषा खलु। अनन्तरं सः किञ्चित् वेदमन्त्रादिकमपि जानीयात्, यतः ते तथा इच्छन्ति। अतः एतत् मल्टी पर्सनालिटी रूपेण उत्तमसंस्कृतशिक्षकः इदानीं नोपलभ्यते। तथा यदि शिक्षकाः उपलभ्यन्ते तर्हि इदानीं संस्थाः सिद्धाः सन्ति। वस्तुतः पोषकाः अपि सिद्धाः स्वबालं संस्कृते प्रवेशयितुं। समस्यायाः निवारणं कथं? तत्र अन्यापि समस्या दृष्टा मया। इदानीं जनाः पृच्छन्ति, संस्कृते इदानीं पाठ्यसामग्री नोपलभ्यते। अहं संस्कृतं पठितुम् इच्छामि, परन्तु मम रुच्यनुसारं पठनसामग्री मम अपेक्षते। अर्थात् नूतनकथानाम्, अद्य कश्चन लेखः अद्यतनविषये, अद्य मनमोहनसिंहमहोदयस्य दिवङ्गमनं जातं, तस्य विषये अहं संस्कृते पठितुम् इच्छामि, सामग्री मम उपलभ्यते वा न उपलभ्यते। अर्थात् इदानीं वयं विकिपीडिया संस्कृतं कुर्वन्तः स्मः। एवम् अन्य अपडेट्, अर्थात् प्रतिदिनम् अद्यतनीकृत्य वार्ताः वा विषयान् वा वयं पठितुम् इच्छामः चेत्, कथाः वा पठितुम् इच्छामः चेत् सामग्री न्यूना अस्ति। संस्कृते अनुवादकाः दुर्लभाः जाताः। संस्कृते अनुवादः, संस्कृते पाठनम् इति विषयद्वये प्रभूततया प्रशिक्षणं करणीयमस्ति। जनाः संस्कृतेन वक्तुं प्रभवन्ति, परन्तु अनुवदितुं न प्रभवन्ति। संस्कृतं जानन्ति, परन्तु पाठयितुं न शक्नुवन्ति। अतः पाठकानां प्रशिक्षणम्, अनुवादकानां प्रशिक्षणम् इति व्यापकरूपेण भारते करणीयमस्ति। तेनैव एतस्याः समस्याः परिहारः। अतः इट्स् ए ह्यूज् पोटेन्शियल् इन्वेस्ट्मेण्ट् प्लेस्। सर्वकारेण अत्र इन्वेस्ट्मेण्ट् करणीयं देशहिताय। इदानीं तु वयं सर्वदा सम्भाषणम् इति वदन्तः स्मः, कुर्वन्तः अपि स्मः। अधिकाः सम्भाषणं कुर्वन्ति, सम्भाषणं कर्तुं ते पठन्ति च। शास्त्रपर्यन्तम् इति अस्माकं लक्ष्यमस्ति। शास्त्रपर्यन्तं वयम् इदानीं गच्छन्तः स्मः वा, अस्माकं लक्ष्यं प्रति वयं गच्छन्तः स्मः वा, नो चेत् अत्र अस्माकं क्लेशः अस्ति वा? एकः क्लेशः अस्ति मया दृष्टः। यद्यपि संस्कृतभारत्यामपि ये सामान्यकार्यकर्तृरूपेण प्रविशन्ति, सम्भाषणवर्गे प्रविशन्ति, तदनन्तरं संस्कृताध्ययने, काव्याध्ययने, व्याकरणाध्ययने च प्रवर्तन्ते, 3-4 वर्षानन्तरं ते चिन्तयन्ति मया किञ्चित् एकं शास्त्रम् अध्येतव्यमिति। तत्र प्रवेष्टुं फार्मल् एजुकेशन् मध्ये महाविद्यालयेषु, विश्वविद्यालयेषु प्रवेशं प्राप्य शास्त्राध्ययने ते प्रवृत्ताः भवितुं नार्हन्ति, यतः तेषां वृत्तिरस्ति। अथवा यस्मिन् नगरे सामान्यजनाः वसन्ति तस्मिन् नगरे सा व्यवस्था न भवति। महानगरेषु यद्यपि ते दूरे वसन्ति, घण्टाद्वयं गत्वा कुत्रचित् एकस्मिन् केन्द्रे शास्त्राध्ययनं कर्तुं न प्रभवन्ति इति क्लेशः इदानीम् अस्ति। अर्थात् दिस् इस् ट्रान्सिशन्। सम्भाषणम् एकः स्तरः, पठनं सामान्यसंस्कृतपठनं, काव्यपठनमिति एकः स्तरः, शास्त्राध्ययनमिति चतुर्थः स्तरः। लक्ष्यमिति अपि वक्तुं शक्नुमः। लक्ष्यं, परन्तु तत्र गन्तुं मध्ये सेतुः नास्ति, सम्यक् सेतुः नास्ति। इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयद्वारा दीक्षा कार्यक्रमः इति कश्चन कार्यक्रमः क्रियते। प्रथमदीक्षा, द्वितीयदीक्षा, तृतीयदीक्षाक्रमेण पञ्चमदीक्षायां शास्त्रप्रवेशः भवति। प्रथमदीक्षायां सम्भाषणं,
अर्थात सामान्य संस्कृतं, द्वितीयदीक्षायां व्याकरणविशेषाः, तृतीयदीक्षायां काव्यं, चतुर्थदीक्षायां शास्त्रप्रवेशः, पञ्चमदीक्षाक्रमे सम्पूर्णशास्त्रे प्रवेशः, न्याये व्याकरणे मीमांसायाम् एवं प्रवेशः जायते। पंचकाध्ययनकाले सः सहजतया शास्त्रलोकं प्रविशति इति क्रमः। एवं संस्कृतभारत्यामपि अयमेव क्रमः स्वीकृतः। फार्मल् एजुकेशन् पर्यन्तं वयं तान् नेष्यामः, तदानीं ते स्वतन्त्राः भूत्वा पठन्तु इति। परन्तु इदानीं तत्सर्वं कारयितुम् अस्माभिः सेतुबन्धः निर्मातव्यः। ये छात्राः शास्त्राध्ययनं प्रविशन्ति, शास्त्राध्ययनं कर्तुं प्रभवन्ति, तेषां कृते व्यवस्था कल्पनीया। तदर्थं संस्कृतभारत्यामपि विद्वत् परिषद् इति काचित् परिषत् कृता। संस्कृतभारत्यां विद्वत् परिषदि च नैके विद्वांसाः इदानीं संलग्नाः। वयं शास्त्रशलाकापरीक्षामपि आयोजयामः। तद्वारा शास्त्रछात्राणामपि परीक्षामुखेन तेषां पुरस्कारादिकं दत्त्वा शास्त्रे तान् प्रेरितान् कुर्मः इत्यपि विचारः चलति। शास्त्राध्ययनाय नैके विश्वविद्यालयाः इदानीं तदेव प्रष्टुमागतः, शास्त्राध्ययस्य कः उपायः उत्तमः वरः भवति? इदानीं शास्त्राध्ययनमपि किमर्थम् इति प्रश्नः भवति। स्तरद्वयमस्ति। सम्पूर्णशास्त्राध्ययनं पारम्परिकपद्धत्या इति इदानीम् अत्यन्तं प्रसिद्धः जातः। उदाहरणं चेन्नै प्रदेशे अथवा तमिळ्नाडु, कर्नाटक, द्रविडदेशेषु, सामान्यतः दक्षिणदेशेषु तेनाली परीक्षा इति काचन परीक्षा वर्तते, शास्त्रपरीक्षाक्रमः अस्ति। महाराष्ट्रेषु नगरपरीक्षा इति काश्चन परीक्षाक्रमः अस्ति। उत्तरदेशेष्वपि परीक्षाक्रमः अस्ति। एतेषु सर्वेषु परीक्षाक्रमेषु पारम्परिकपद्धत्या सम्पूर्णं एकस्य शास्त्रस्य नानाग्रन्थान् सम्पूर्णशः अध्ययनं कृत्वा परीक्षां यच्छन्ति छात्राः। तदर्थं परीक्षकाः अपि उत्तमोत्तमपरीक्षकाः राष्ट्रे प्रसिद्धाः तत्र आयान्ति। वाक्परीक्षा भवति, लेखनपरीक्षा भवति। इदानीं बालिकाछात्राः अपि परीक्षां यच्छन्त्यः सन्ति। अतः इदानीं तत्र शास्त्रपरीक्षासु भागं गृह्णतां छात्राणां संख्या वर्धिता अस्ति। स्ववृत्तिमपि त्यक्त्वा शास्त्राध्ययने प्रवृत्ताः जनाः सन्ति। एषः एकः क्रमः। द्वितीयः क्रमः, विश्वविद्यालयेषु प्रवेशं प्राप्य तत्र शास्त्राध्ययनक्रमः। एषः अपि क्रमः इदानीम् आरब्धः। द्विधा क्रमेण इदानीं शास्त्राध्ययनं सम्यक् प्रचलति। क्रमान्तरमपि वयं योजयितुम् इच्छामः। अस्मिन् वर्षे केन्द्रीयसंस्कृतविश्वविद्यालयद्वारा ये शास्त्राध्ययनं कृतवन्तः छात्राः तेषां कृते वयं छात्रवृत्तिं विशेषतः दत्त्वा राष्ट्रस्तरे तादृश पारम्परिकछात्राणां सङ्ग्रहणं कृत्वा वयं IIT इत्यादि संस्थासु प्रेषयामः। तत्र ते पाठयन्ति, नूतनविषयान् पठन्ति च। तद्वारा नूतनसेतुभूतान् जनान् वयं निर्मास्यामः, ये अन्यानपि अर्थात् कंप्यूटर साइंस, केमिस्ट्री इत्यादिषु ये विद्वांसः सन्ति तज्ञाः, तेषां कृते शास्त्राध्ययनाय, तेषां कृते अपेक्षितशास्त्राध्ययनाय एते सज्जाः भवन्ति। तादृशकल्पनापि अस्माभिः क्रियमाणा अस्ति। इदानीम् एकः व्यक्तिः संस्कृतं पठितुम् आगच्छति, संस्कृतार्थं किमपि कर्तुम् इच्छति, देशार्थं किमपि कर्तुम् इच्छति इत्युक्ते तस्य कृते भवतः मार्गदर्शनं किं भवति? सामान्यव्यक्तिः, लघुव्यक्तिः। मम एवं काचित् दृष्टिरस्ति। स्वस्वशास्त्रेषु अथवा स्वस्वक्षेत्रेषु भवतां या परिणतिः अस्ति सा परिणतिः रक्षणीया। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। स्वधर्मे निधनं श्रेयः अर्थात् स्वधर्मे निष्ठा अपेक्षिता। भवान् कंप्यूटर् तज्ञः अस्ति अथवा भवान् मीडिया क्षेत्रे प्रसिद्धः अस्ति अथवा भवतः परिणतिरस्ति, तत् त्यक्त्वा न कुर्वन्तु। तस्य विनियोगं कृत्वा संस्कृतशास्त्राणां तद्वारा प्रचारः प्रसारः कथं भवेत् इति कार्यं कुर्वन्तु। कश्चन विधिक्षेत्रे अस्ति, विधिक्षेत्रे वकीलः अस्ति, अड्वकेट् अस्ति, सः स्वक्षेत्रे संस्कृतस्य विनियोगः कथं करणीयः इति तत्र कार्यं करणीयं। कश्चन वैद्यः अस्ति, स्वक्षेत्रे कथं संस्कृतस्य विनियोगः करणीयः, शास्त्राणां विनियोगः करणीयः इति तद्विषये चिन्तनीयम्। अतः भवन्तः यदि संस्कृतं प्रति किमपि कर्तुम् इच्छन्ति तर्हि संस्कृतद्वारा किमपि प्राप्य स्वक्षेत्रे कार्यं कुर्वन्तु इति मम निवेदनम्। इदानीम् अस्माकं तु नीड् आफ् द हार् इति वदन्ति किल, एतत् क्षणे करणीयम् इति किमपि फील्ड् अस्ति वा? कस्मिंश्चित् क्षेत्रे झटिति एतत् करणीयम् इति चेत् किं करणीयं संस्कृतक्षेत्रे? पश्यतु, संस्कृतक्षेत्रे एतत् चिन्तनं करणीयम् अस्माभिः। संस्कृतं सर्वेषां, संस्कृतं सर्वत्र इति। संस्कृतं सर्वत्र,
सर्वक्षेत्रेषु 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 संस्कृतं कथं नेतव्यमिति नीड् आफ् द आवर्। एतद् एकमपि क्षेत्रं त्यक्तं न स्यात्, तत्र एकः संस्कृतस्य प्रतिनिधिः गच्छेत्, तत् प्रथमं सर्वं करणीयं। द्वितीयम्, अस्माकं संस्कृतशास्त्राणां विनियोगक्षेत्रं किं किम् अस्ति इति इदानीं द्रष्टव्यमस्ति। केवलं संस्कृतम् अधीत्य किं प्रयोजनं नास्ति, विनियोगः कुत्र कुत्र करणीयः, कस्मिन् कस्मिन् क्षेत्रे साक्षात् विनियोगः भवति इति पश्यामः। अद्य झटिति विनियोगः अर्थक्षेत्रे अस्ति, झटिति विनियोगः सङ्गणकक्षेत्रे अस्ति, भाषाक्षेत्रे अस्ति, वैद्यक्षेत्रे अस्ति, अर्थात् हेल्त् एण्ड् वेल्त् इति उच्यते खलु उभयत्र, हेल्त् एण्ड् वेल्त्, तदनन्तरम् एण्टर्टैन्मेण्ट्, अनन्तरम् इकोलजि, एतेषु क्षेत्रेषु झटिति संस्कृतशास्त्राणां विनियोगः आरब्धव्यः। भारतीयदृष्टिः तत्र भवेत्, तेन यः परिणामः दृश्यते तस्य परिणामतः सर्वे संस्कृतं स्वीकुर्वन्ति। इदानीं समाजे ईदृशाः जनाः सन्ति ये वदन्ति मम तु संस्कृतस्य आदरः अस्ति, किन्तु अहं संस्कृतं पठितुं न शक्नोमि, नो चेत् न इच्छामि इति जनाः सन्ति किल, तेषां कृते भवतः मेसेज् किम्? पश्यतु, संस्कृतं न जानामि चेत् कोऽपि दोषो नास्ति, एतावत्पर्यन्तं न ज्ञातं नाधीतं, संस्कृतज्ञेन सह कार्यं कर्तुं शक्नुवन्ति। वस्तुतः सर्वं सर्वेण ज्ञातव्यमिति नास्ति सम्पूर्णशः, परन्तु यदि संस्कृतम् इच्छन्ति, संस्कृतात् किमपि इच्छन्ति, केनचित् अहं पृष्टः संस्कृतेन किं प्रयोजनम् इति, संस्कृतेन किं प्रयोजनम् इति चेत् भवतः यत्किमपि भवतः प्रयोजनं तत् संस्कृते अस्ति, तत् संस्कृतेन तदेव प्रयोजनम् इत्युक्तं। भवतः यत् प्रयोजनं, भवतः मनसि एतादृशप्रयोजनं जीवने प्राप्तव्यमित्यस्ति, तत् संस्कृतेन प्राप्यते। अतः संस्कृतेन किं प्रयोजनमिति न पृच्छतु, भवतः प्रयोजनं किमिति कथयतु, तत् संस्कृतस्य भवति इति मया उक्तम्। अतः तद्दृष्ट्या समाजे भवतः व्यक्तिशः भवतः किं लक्ष्यं तत् संस्कृतद्वारा कथं प्राप्नोति इति सम्बन्धं स्थापयति चेत् तत् कर्तुं शक्नोति। अतः तावत् कार्यं सर्वे कर्तुं शक्नुवन्ति। इदानीं तु संस्कृतम् इति उक्त्वा वयं समाजे गच्छामः चेत् भवतः अनुभवेन भवान् वदतु महोदय, तेषां जनानां प्रतिक्रिया कथम् अस्ति? आश्चर्यं भवति। पूर्वम् अहं यदा एषु दिनेषु संस्कृतं यदि विमानपत्तने वा अथवा विमानेषु वा यात्रायां वा संस्कृतप्रयोगम् अहं करोमि मोबैल् द्वारा, इदानीं जनाः झटिति पश्यन्ति एतत् संस्कृतं किम्। ममैव अनुभवः, चेन्नैनगरे एकवारम् अहम् आटो रिक्षा यानेन गच्छामि स्म, तदानीं कश्चन सः आटो चालकः मां पृष्टवान्, भवान् संस्कृतं वदति? मया पृष्टं संस्कृतं कदापि श्रुतं न इत्युक्तवान् सः। तर्हि कथं ज्ञातवान् संस्कृतम् इति? सः उक्तवान् अम् अहा भवति चेत् संस्कृतम् इत्युक्तवान्। अर्थात् सामान्यजनः अपि संस्कृतम् अभिजानाति। संस्कृतविषये आदरः अपि वर्धितः अस्ति, पूर्ववत् संस्कृतविषये अनादरो नास्ति। समाजे एष आदरभावः अस्माकं पुञ्जी इति उच्यते, तदेव अस्माकं मूलधनं, तदुपयुज्य अस्माभिः बहु अर्जयितुं शक्यते। इदानीम् अस्मान् प्रति अनेकाः आगच्छन्तः सन्ति, सर्वेषामपि वयम् इदानीम् उत्तरं न दद्मः एव, अधिकाः नष्टाः भवन्ति। एतत्तु कथं निवारयामः? ये संस्कृतं पठितुम् आगच्छन्ति, उत्तम रेस्पान्स् नास्ति, अहं गच्छामि इति केचन सन्ति किल समाजे, तैः चिन्ता न करणीया। इदानीं वस्तुतः संस्कृतम् अध्येतव्यं चेत् आन्लैन् मुखेन बहवः अवसराः सन्ति। किमर्थं जनाः क्वचित् कश्चन अवसरः न प्राप्तः इति खिन्नाः किमर्थं भवन्ति इति अहं न जानामि। तत्तद्रुच्यनुसारं तेषां योग्यतानुसारं स्तरानुसारञ्च पाठयितारः आन्लैन् मुखेन लभ्यन्ते अधुना। अतः केनापि माध्यमेन यदि आसक्तिरस्ति, श्रद्धा वर्तते, तर्हि जनानां कृते अवसराः विपुलाः सन्ति। तत्र गत्वा तत् कार्यं कर्तुं शक्यते। तैः खिन्नता न कर्तव्या इति मम निवेदनम्। इतोपि केचन जनाः स्वजीवनस्य लक्ष्यमेव संस्कृतदूषणम् इति केचन सन्ति। आजन्म संस्कृतं दूषयन्तः ते मरणं प्राप्नुवन्ति, तेषां कालः समाप्तः भवति। तथापि अस्मान् उद्दिश्य यदि प्रश्नान् पृच्छन्ति, भवतः अभिप्रायः कः? तेषां कृते उत्तरं दातव्यं वा, नो चेत् मास्तु इति अस्माकं कार्ये वयं पश्यामः वा? पौण्ड्रकवासुदेवाः सर्वदा भवन्ति, कृष्णस्य दूषणं सर्वदा कुर्वन्ति। उत्तरं दातव्यं वा, मास्तु वा? उत्तरं न दातव्यं। संस्कृतस्य तथापि अनिवार्यं भवति किल सर्वदा संस्कृतम्। अत एव कृष्णेनापि कदापि ये कृष्णं दूषितवन्तः तेषां विषये किमपि अनुचितं नाचरितं। यदा च ते अपराधं कृतवन्तः, शताधिक अपराधान् कृतवन्तः, तदानीम् अन्ततो गत्वा तेन एकवारं कृतम्। अतः वस्तुस्तु उत्तरेण किं प्रयोजनं नास्ति, क्रिया केवलम् उत्तरम्। अस्माभिः क्रिया करणीया, समाजे अस्माभिः गन्तव्यं, समानशीलाः
रुचयः जनाः सन्ति तेषां कृते श्रमः करणीयः, न तु दूषकाणां विषये श्रमः करणीयः। महान् सन्तोषः। उत्तम पाड्कास्ट् वयम् इदानीं कृतवन्तः। भवान् अत्र आगतवान् इति महान् सन्तोषः। पुनः एकवारं स्वागतम् इति अहं प्रार्थयामि। धन्यवादः। धन्यवादः भवते, भवतः परिवाराय च, यद्वारा एतत् चानल् मुखेन नानाजनाः संस्कृतरुचयः जनाः एतत् सम्भाषणं संवादं पश्यन्ति, तेषां सर्वेषां कृते मदीयधन्यवादाः, प्रणामाश्च, नमो नमः।